श्रीकृष्णपरब्रह्मणे नमः। श्रीमद्भगवद्गीता। अहं वैश्वानरो भूत्वा। अहं वैश्वानरो भूत्वा। प्राणिनां देहमाश्रितः। प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः। प्राणापानसमायुक्तः। पचाम्यन्नं चतुर्विधम्। पचाम्यन्नं चतुर्विधम्। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः। प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। నీ జఠరాగ్నిలో ఉండి ఆహారాన్ని జీర్ణం చేసేది నేనే. వైశ్వానరుడనైన నేను జీవుల యొక్క శరీరముల యందు జఠరాగ్నిగా ఉండి ప్రాణము అపానములతో కూడిన నాలుగు విధములైన ఆహారమును జీర్ణము చేయుచున్నాను. I help you digest food in your stomach. Having become the fire Vaishwanara, I abide in the body of living beings and associated with the prana and apana, digest the fourfold food.